अर्चितानाममूर्तानां पितृणादीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनादिव्यचक्षुषाम्। इन्द्रादिना च नेतारो दक्षमारीचयोस्तथा सप्तर्षिणा तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्यचन्द्रासमोस्तथा तान् नमस्याहं सर्वान् पितॄनसुदधावपि। नक्षत्राणां ग्रहाणां च वायज्ञो नर्भस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलि। देवर्षिणा जनित्रिश्च सर्वलोकनमस्कृतान् अच्छस्य सदा दातॄन् नमस्तेऽहं कृताञ्जलि। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलि। नमो गणेभ्यः सप्तस्थ लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्या नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत एतदशेषत ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तय जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिण। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानश नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुज। अर्चितानाममूर्तानां पितृणादीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनादिव्यचक्षुषाम्। इन्द्रादिना च नेतारो दक्षमारीचयोस्तथा सप्तर्षिणा तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्यचन्द्रासमोस्तथा तान् नमस्याहं सर्वान् पितॄनसुदधावपि। नक्षत्राणां ग्रहाणां च वायज्ञो नर्भस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलि। देवर्षिणा जनित्रिश्च सर्वलोकनमस्कृतान् अच्छस्य सदा दातॄन् नमस्तेऽहं कृताञ्जलि। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलि। नमो गणेभ्यः सप्तस्थ लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्या नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत एतदशेषत ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तय जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिण। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानश। नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुज।